व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः प्रचलति। अद्य येषां सूत्राणां व्याख्यानं जायमानं वर्तते तानि सूत्राणि सन्ति ति विंशतेर्डिति टेः नस्तद्धिते यस्येति च एतानि सूत्राणि वर्तन्ते। तत्र तावत् ति विंशतेर्डिति इति सूत्रविषये काशिकाकारः किं वदति तावत् पूर्वं विचार्यते। काशिकाकारः कथयति अस्य भस्य विंशतेः तिशब्दस्य डिति प्रत्यये परतः लोपः भवति। अर्थात् भ संज्ञकः यः विंशति शब्दः तद्घटकस्य ति इति अंशस्य लोपः भवति। कस्मिन् परे? डकार इति संज्ञके प्रत्यये परे। तत्र प्रयोगः वर्तते विंशत्याक्रीतः विंशकः। एवं अत्र विंशत्याक्रीतः इति विग्रहे अत्र विंशत्रिंशद्भ्यां डुवन संज्ञायाम् इस सूत्रेण डुवन प्रत्ययः भवति। डुवन इति प्रत्ययः डित् वर्तते। तत्र डकारस्य नकारस्य च संज्ञायां लोपे च कृते सति वकारः वु इति अवशिष्यते। तस्य स्थाने योर्नाको इति सूत्रेण उक् इति आदेशः भवति। अत्र ति एतस्य अंशस्य लोपे अनेन सूत्रेण डिति डुन् इति प्रत्यये परे विंश घटकः यः शकारः शकार घटकः अकारः तस्यापि यस्य इति चेत् सूत्रेण लोपे वर्ण सम्मेलने च कृते स्वादिकार्ये कृते विंशकः इति भवति। एवं विंशं शतम् अत्रापि विंशतिः अधिका अस्मिन् इति विग्रहे षदन्त विंशतेश्च इति सूत्रे अत्र ड प्रत्ययः वर्तते। तेन ड प्रत्यये कृते सति ड इति घटकस्य डकारस्य संज्ञालोपे च कृते सति विंशति अ इत्यवस्थायां ति भागस्य ति विंशतेर्डिति सूत्रेण लोपे भसंज्ञायां जातायां सत्याम् अनन्तरं यशेति अकारस्य विंश घटकस्य शकाराघटकस्य अकारस्य च लोपे सति विंशं शतम् इति भवति। एवं विंशतेः पूर्णः विंशः अत्रापि तेनैव सूत्रेण न क्षमतां तत्र विंशतिः पूर्णः इति विग्रहे विंशतेः पूर्णम् इति विग्रहे अत्र तस्य पूर्णे डट् इति सूत्रेण डट् प्रत्ययः तत्रापि ति घटकस्य लोपे यस्य इति शकार घटकस्य अकारस्य लोपवर्ण सम्मेलने स्वादिकार्ये च कृते सति विंशः एवमेव एकविंशः एकविंशतिः पूर्णः अस्य इति एकविंशः एवं रूपेण अत्र विचारः वर्तते। प्रश्नः भवति अत्र डिति इति कथम् उक्तं वर्तते। केवलं ति विंशतेः प्रत्ययः इत्यस्य अधिकारः चलत्येव अतः प्रत्ययः इति स्यात् प्रत्यये परे
ति भागस्य लोपः भवति विंशति शब्दघटकस्य। तदा उच्यते इत्थं नोच्यते चेत् अत्र विंशत्या अत्र दोषः स्यात्। अत्र विंशत्या इत्यत्र डित् प्रत्ययः नास्ति। अत्र टा प्रत्ययः इति मन्ये वर्तते विंशत्या, तेन अत्र टा प्रत्ययः डित् नास्ति इति कृत्वा अत्र लोपः ति भागस्य न भवति, तेन यणि सति विंशत्या इति विजायते। एवं रूपेण एतस्य सूत्रस्य व्याख्यानम् अत्र काशिकाकारेण कृतं वर्तते। अत्र एतद्विषये अत्र भाष्यकारस्य तत्र व्याख्यानं कीदृशं विचारयामः वयं। तिग्रहणं किमर्थम् इति प्रथमः प्रश्नः भवति। विंशतेर्लोपः स्यात् इत्येव अर्थः भवेत् नाम तेन विंशते घटकस्य इकारस्य लोपः, तेन तकारस्य अपि लोपः स्यात्। तिग्रहणं किमर्थम्? न विंशतेः डिति लोपः इत्येव उच्यते। तत्र विंशतेर् डिति लोपः इत्येव कथयेत्। कथं तत्र तिग्रहणम् अत्र कृतं वर्तते? कारणम् इत्थं वर्तते, अत्र ति इति भागस्य अभावेपि अत्र डितिभस्य टेर् लोपः इति टे सूत्रस्य अर्थः वर्तते। तो स्वयमेव तत्र टि लोपः स्यात् ति इति ग्रहणं विनापि। तर्हि किमर्थम् अत्र ति ग्रहणं कृतम् इति प्रश्नः। उच्यते नैवं शक्यम् विंशते डिति लोपः इति यत्युच्यमाने अन्त्यस्य प्रसज्येत। यतो हि अन्त्यस्य कथं प्रसज्येत? अत्र ति घटकस्य इकारस्य लोपः प्रसज्येत, अतः अन्त्यस्य लोपः न भवेत् इति कृत्वा अत्र ति भागस्य सम्पूर्णस्य लोपः स्यात्। एतदर्थम् अत्र ति ग्रहणम् अत्र कृतं वर्तते। तेन किं भवति? अत्र निर्देश्यमानस्य आदेशाः भवन्ति इति रीत्या अत्र ति भागस्यैव लोपः स्यात्, न केवलं न तु अन्त्यस्य इति तात्पर्यम्। अर्थात् तत्र निर्देश्यमानं लोपस्य तत्र निर्दिष्टः शब्दः तत्र अंशः ति इति वर्तते, तस्यैव लोपः भवति। अत्र भाष्यकारः कथयति सिद्धो अन्त्यस्य यस्य इति लोपे नैव। तात्पर्यं किं भवति? अन्त्यस्य लोपार्थं तावत् तिग्रहणम् अत्र यत् कृतम् इत्थं यद् भवान् वदति तन्नोचितम्। कथमिति? यस्येति चेति सूत्रेण विकारस्य लोपः स्यात् अन्त्यस्य। यदा यस्येति चेति सूत्रेण तस्य लोपः स्यात्, तर्हि अत्र अन्त्यलोपार्थं विंशतेः डिति इति सूत्रं कथं कृतं स्यात्? तत्सूत्रं व्यर्थीभूय कल्पयेत यत् डित् सामर्थ्यात् टेर् लोपः भवति इति कल्पना कर्तुं शक्नुयात्। अतः अत्र तिग्रहणस्य आवश्यकता नास्ति। तिग्रहणं विनापि आरम्भ सामर्थ्यात् अनेन सूत्रेण ति इति टेः लोपः स्यात्। यतैव भाष्यकारः कथयति सिद्धो अन्त्यस्य यस्येति लोपेनैव तत्र आरम्भ सामर्थ्यात् ति शब्दस्य भविष्यति। अतः तिग्रहणस्य अत्र न काचन आवश्यकता वर्तते। तत्र अग्रे भाष्यकारः तिग्रहणस्य प्रयोजनं कथयति। कुतो नु खल्वेतत् अनन्त्यार्थे आरम्भे ति शब्दस्य भविष्यति न पुनः अङ्गस्य। यदा विंशतेः डिति लोपः इति उच्यते, तर्हि कुतो न खल्वेत अनन्त्यार्थे आरम्भे।
अत्र अन्त्यार्थः आरम्भः नास्ति, अपि तु तत्र ति शब्दस्य भविष्यति, न पुनः ति शब्दस्यैव लोपः स्यात्। सम्पूर्णस्य विंशति इति अङ्गस्य लोपः न स्यात्। अत्र कः अनुकूलः तर्कः? अतः कुतो नु खल्ये तत् अनन्त्यार्थे आरभ्ये ति शब्दस्य भविष्यति, न पुनः अङ्गस्य इति। अनया रीत्या यदा विचार्यते तदा इत्थं प्रतीयते यत् तिग्रहणं विना विंशकः विंशः इत्यादि प्रयोगाणां सिद्धिः न भवितुमर्हति। अतः तिग्रहणम् अत्र करणीयम्। तदा पुनः प्रश्नः भवति, अथ क्रियमाणेऽपि तिग्रहणे अन्तस्य कस्मात् न भवति? यदा तिग्रहणम् अत्र क्रियते तदापि तु अत्र विंशतेः तत्र ति इत्यस्य लोपः भवति। ति इत्यस्य लोपः भवति यदा एवमुच्यते तदा अलोन्त्यस्य इति सूत्रस्य प्रसङ्गः स्यात्। तर्हि ति घटकस्य इकारस्यैव लोपः स्यात्, न तु सम्पूर्ण ति शब्दस्य। अथ क्रियमाणेऽपि ति ग्रहणे अन्त्यस्य कस्मात् न भवति? अतएव प्रश्नः भवति। प्रश्नस्य कार्यम् इत्थं वर्तते, तेः इति षष्ठी तेन अलोन्त्यस्य सूत्रेण अन्त्यस्य लोपस्य प्राप्ति स्यात् तिग्रहणेऽपि। अतः तिग्रहणं ग्रहणेऽपि न कार्यसम्पत्तिः। तदा उच्यते भाष्यकारेण निर्दिश्यमानस्य आदेशः भवन्ति इति न भविष्यति। अर्थात आदेशाः कुत्र भवन्ति? निर्दिश्यमानस्य भवन्ति। अतः सूत्रे निर्दिश्यमानः मानं किं वर्तते? तत्र विंशति घटकः ति वर्तते। ति विंशतिरिति इति सूत्रे तस्माद् हेतोः निर्दिश्यमानस्य ति इत्यस्यैव लोपः स्यात्, न तु अन्त्यस्य। अर्थात् निर्दिश्यमानस्य आदेशः भवन्ति इति परिभाषया अलोन्त्य परिभाषा अत्र बाध्यते इति वक्तुं शक्यते। अतएव अत्र कैयटः निर्दिश्यमानस्य आदेशः भवन्ति इति विषये कथयति, न अनेन परिभाषया व्यापारः कथ्यते, न हि निर्दिश्यमान परिभाषा अलोन्त्यस्य आदेः प्रत्ययोर्बाधिका एतयोः निर्विषयत्व प्रसंगात्। तस्मात् तिग्रहण सामर्थ्यात् अलोन्त्यस्य इत्यस्य अनुपस्थाने सर्वस्य तेर्लोपो भवति इति अयम् अस्य भाष्यस्य अर्थः। सम्यक्तया प्रतिपादितवान् कैयटः। सः कथयति, वचन सामर्थ्यात् अलोन्त्य परिभाषायाः अनुपस्थानं भवति। अर्थात् यदा सम्पूर्णस्य ति इत्यस्य लोपस्य प्राप्तिः यदा भवति तदा अलोन्त्यस्य परिभाषा तेनैव बाध्यते। षष्ठी निर्देशात् अत्र लोपः प्राप्तिः भवति। तेन अत्र किं जायते? अनया ज्ञायते यत् या निर्दिश्यमानस्य आदेशः भवन्ति इति परिभाषा अनेन केवल परिभाषायाः व्यापारः कथितः, यत् अनया परिभाषया अत्र विभागस्यैव लोपः भवति, अन्यस्य लोपः न भवति। एवं नास्ति यत् अनया परिभाषया अलोन्त्यस्य आदेः परस्य इत्यतयोः बाधा भवति। अन्यथा सर्वत्र निर्दिश्यमानस्य आदेशः भवन्ति इत्यनेनैव स्यात्। किमर्थम् अलोन्त्यस्य इति परिभाषायाः इति एवं वक्तुं शक्यते। अतः अत्र असंशितिः ति शब्दस्यैव लोपः भवति। ति ग्रहणे सति तु तेर्लोपः एव जायते इति एवं रूपेण अत्र भाष्यस्य तात्पर्यं वदति। अत्र निर्दिश्यमानस्य आदेशाः भवन्ति इति परिभाषाम् आदाय प्रतीकम् आदाय परिभाषा प्रतीकम् आदाय अत्र नागेशः अपि किञ्चित् कथयति। सः कथयति, द्वयोः दशतोर्विन् आदेशः
शति प्रत्ययश्च भवति तेन विंशतिः इति शब्दः भवति। अस्मिन् पक्षे अनर्थकत्वात् अर्थतो हि अत्र शति प्रत्ययः, अत्र समुदायः अर्थवान् भवति, समुदाय घटकः अंशः अनर्थकः भवति। तेन तिलोप विषये अत्र अलोन्त्यस्य सूत्रस्य प्रवृत्तिरेव न स्यात्। कथमिति नानर्थके लोन्त्य विधिः इति परिभाषा वर्तते। अतः नानर्थके लोन्त्य विधिः इति परिभाषायाः प्रसक्त्वात् अत्र अलोन्त्य इत्यस्य प्राप्तौ अनया परिभाषया अत्र सर्वस्य प्राप्तिर्भवति। अपि च अपरोऽपि एकः पक्षः, यत् विंशति इति शब्दः अव्युत्पन्न प्रातिपदिकम् इत्यपि एकः पक्षः वर्तते। तस्मिन् पक्षे पि तत्र ति इति अनर्थकमेव वर्तते। व्युत्पन्न पक्षे तु शुद्धरूढत्वात् अत्र अनर्थकत्वम् इति अनया रीत्या अलोन्त्यस्य इति सूत्रस्य प्राप्तिर् न भवति इति नागेशः प्रतिपादितवान्। फलतः अत्र ति इत्यंशस्य लोपाय निर्दिश्यमानस्य परिभाषा परिज्ञापन तत्र परिभाषया ति इत्यंशस्य सर्वस्य अत्र प्राप्तिर्भवति। तदर्थम् अत्र ति ग्रहणम् आवश्यकमेव इति भाष्यकारः प्रतिपादितवान्। अस्तु, अग्रे सूत्रं वर्तते टेः इति सूत्रम्। टेः इति सूत्रविषये अत्र काशिकाकारः वदति टी संज्ञकस्य लोपः भवति डकार इति संज्ञके प्रत्यये परे इति। डकार इति संज्ञके प्रत्यये परे टी संज्ञकस्य अंशस्य लोपः भवति। प्रयोगः वर्तते कुमुद्वान नड्वान वेतस्वान उपसर्जः मन्दुरजः त्रिंशता क्रियतः त्रिंशकः एवं एते प्रयोगाः दत्ताः सन्ति। अत्र एतेषां प्रयोगाणां विषये तत्र विचारं कुर्मः। अत्र कुमुद नड वेतस एतेभ्यः शब्देभ्यः अत्र यः प्रत्ययः भवति सः प्रत्ययः अस्ति डमत् प्रत्ययः। अयं डमत् प्रत्ययः चतुरार्थिके कथितः वर्तते। तत्र चतुरार्थिक विषये अत्र सूत्रमस्ति। तत्सूत्रं वर्तते अत्र कथयामि तावत्। कुमुद नड वेतसेभ्यो डमतु इति सूत्रं वर्तते। कुमुद शब्दात् नड शब्दात् वेतस् शब्दात् डमतु प्रत्ययः भवति। तेन अत्र डमतु प्रत्यये सति अत्र मत इति अवशिष्यते। यतो हि डकारस्य चुटु इति सूत्रेण तु घटकस्य उकारस्य उद्देश्य नासिक इति सूत्रेण पकारस्य च हलन्त इति सूत्रेण इति संज्ञा तस्य लोपस्य लोपः भवति। तेन
कुमुद मत इति भवति। अत्र कुमुद्वान् अत्र टी संज्ञका भवति कुमुद इत्यत्र द घटकः अकारः तस्य लोपः भवति अनेन मादुधायास्य मतुर्वा इति सूत्रेण अत्र मत घटकस्य मकारस्य स्थाने अत्र वकारः भवति मादुधायास्य मतुर्वादिभ्यः इति सूत्रेण तेन कुमुद्वत् इति भवति स्वादिकारे कृते सति पुल्लिंगे कुमुद्वान् एव नड शब्दादि डमतु इति प्रत्यय कृते सति तथैव नड्वान् वेतस्वान् इत्यत्रापि वेतस इति शब्दः वर्तते न तु वेतस इति सकारान्तः। अतएव सूत्रे कुमुद नड वेतसेभ्यो डमतु इति लिखितं वर्तते। वेतस इति सकारान्तः शब्दः नास्ति अपि तु अकारान्तः शब्दः वर्तते। अन्यथा कुमुद नड वेतसेभ्यः इति निर्देशः सूत्रघटकः न भवितुमर्हति। फलतः अत्रापि टी भवति स घटकः अकारः तस्य लोपे कृते सति वेतस्वान् इति रूपं भवति। एवं उपसरसि जातः उपसर्जः अत्र सप्तम्यां जनेर् डः इति सूत्रेण ड प्रत्ययः वर्तते। तेन अत्र उपसरस तत्र उपसरसि जातः अत्र जन धातोः अत्र डन् प्रत्ययः तेन जन घटकः टी भवति अन् इति तस्य रूपः भवति उपसर्जः। एवं मन्दुर्जः मन्दुरे जातः मन्दुर्जः त्रिंशता क्रीतः त्रिंशकः अत्रापि त्रिंशाभ्यां ढून् अत्र ढून् प्रत्ययः अत्र वुन् इति अवशेषते त्रिंशः इति रूपं सिद्ध्यति। डिति अभस्यापि अनुबन्धकरण सामर्थ्यात् टी लोपः भवति। सिद्धान्त कौमुद्यां डिति भस्यार् टेर् लोपः डित्व सामर्थ्य भस्यापि टेर् लोपः भवति इत्युक्तं वर्तते। तो यत्र कुत्रापि डित्वं वर्तते किन्तु भव संज्ञा न भवितुमर्हति तत्रापि भवति। यथा उपसर्जः मन्दुर्जः इत्यत्र डित्वं तु अस्ति किन्तु तस्मिन् परे भव संज्ञा न भवितुमर्हति। कथमिति? यतो हि भव संज्ञा सर्वनास्थान भिन्नस्य यजादि स्वादि प्रत्ययस्यैव भवति। यकारादि अजादि स्वादि प्रत्ययस्यैव भवति। अत्र ड प्रत्ययः सप्तम्यां जने डः इति सूत्रेण यः विहितः स धातोः विहितः न तु प्रातिपदिकात्। अथ च यश्च ड प्रत्ययः सः स्वादि प्रत्ययः नास्ति। अत्र सुओजति सु इति प्रत्ययम् आदाय शेषाद् विभाषा अत्र कप् प्रत्यय पर्यन्तमेव स्वादि प्रत्ययत्वेन एतेषां ग्रहणं भवति। तेन सर्वस्थान भिन्नस्य कप् प्रत्यावधिकस्य स्वादि प्रत्ययस्य अजादेः प्रत्ययस्य परत्वे एव अत्र टेर् लोपः भवति अनेन सूत्रेण। किन्तु यत्र कुत्रापि यत्र डित्करणं वर्तते भ संज्ञा न भवितुमर्हति तत्रापि डिद् अनुबन्धकरण सामर्थ्यात् तत्र टेः इति सूत्रेण टेर् लोपः भवति इति आशयः वर्तते अस्य काशिका ग्रन्थस्य। अस्तु तावत् वयं विचारयामः भाष्यग्रन्थम् एतस्य सूत्रस्य विषयकम्। तत्र भाष्यकारः कथयति अभस्योपसंख्यानं कर्तव्यम् अर्थात् टेः इति सूत्रेण अभसंज्ञकस्यापि भसंज्ञा भिन्नस्यापि
तत्र प्रकृति विशेषस्य यः टी भागः तस्य लोपः भवति अवश्योपसंख्यानं कर्तुं यापि यथा स्यात् उपसर्जः मन्दुरजः इति दित्यभस्यापि अनुबन्धकरण सामर्थ्यात् भविष्यति इति भाष्यकारस्य आशयः। तात्पर्यम् एतस्य दित्यभस्यापि इति प्रतीकमादाय कैयटः कथयति चुटु इति वचनात् इत संज्ञा तावत् टकारस्य प्रवर्तते। दीर्घाकाशतुषभ्राष्ट्रवजं जे इति निर्देशात् अर्थात चुटु इति सूत्रं किं करोति अत्र कश्चन एवं कथयेत् यदि चुटु इति सूत्रेण लोपः स्यात् तर्हि चुटु इति सूत्रं किं करोति प्रत्यादिभूतस्य च वर्गस्य टवर्गस्य च इति संज्ञां करोति। अत्र प्रत्ययः भवति ड इति तस्य आदिभूतः डकारः तस्य इति संज्ञा कर्तुं शक्नोति चुटु इति सूत्रम्। अतएव दीर्घकाशतुषभ्राष्टं वटं जे इति निर्देशः सम्पद्यते। ततश्च अनुबन्धकरण सामर्थ्यात् भष्य इति प्रकरणम् इह बाध्यते अर्थात भस्य इति अधिकारः टेः इति सूत्रेण अनिवार्यः न भवति। यत्र लभ्यते तत्र भवति यत्र न लभ्यते तत्रापि एतत् सूत्रं प्रवर्तते। अन्यरीत्या इत्थं वक्तुं शक्यते यद् भस्यापि अभस्यस्य अभस्यस्यापि भस्य अभस्यस्यापि भस्य अभस्यापि टेर्लोपः भवति डिति प्रत्यये परे इति वक्तुं शक्यते। एतस्य तात्पर्यं भाष्यकारदृष्ट्या कैयटदृष्ट्या च एतस्यैव समर्थनम् अत्र नागेशः अपि करोति। सः कथयति इति संज्ञा शास्त्रबाधे मानाभावेन अनुपजात विरोध न्यायेन पूर्वमित्वं प्रवर्तते इति भावः। अत्र इत संज्ञा शास्त्रबाधे मानाभावेन अत्र चुटु इति शास्त्रस्य प्रवृत्तिर्न भवति इति कथमिति ते इति सूत्रेण बाधात् अत्र एवं कथयति इत संज्ञा शास्त्र बाधे न किंचित प्रमाणं वर्तते मानाभावेन। तर्हि किं भवति अनुपजात विरोध न्यायेन पूर्वम् इत्थं प्रवर्तते अर्थात अनुपजात विरोध न्यायेन पूर्वम् इत्थं प्रवर्तते अनन्तरं तस्य डित्वात् तत्सामर्थ्यात् अत्र लोपः प्रवर्तते टेः इति कथनस्य आशयः। अत्र यत् कथनं वर्तते ततश्च अनुबन्ध सामर्थ्यात् भस्य इति प्रकरणम् इह बाध्यते इति विषये नागेशः कथयति लिंगेन प्रकरण बाधस्य औचित्यात् इति भावः। तत्र लिंगेन प्रकरणस्य बाधा भवितुम् अर्हति इति रीत्या अत्र एवम् उच्यते यद् भस्य इति सूत्रस्य सम्बन्धः भस्य इति अधिकारसूत्रस्य सम्बन्धः टे इति सूत्रं न भवति इति भाष्यदृष्ट्या अत्र विचारः प्रवर्तते। अस्तु अग्रे सूत्रं वर्तते नस्तद्धिते। नस्तद्धिते इति सूत्रविषये अत्र काशिकाकारः सम्यक्तया प्रतिपादयति। तत्र पश्यामस्तावत् काशिका ग्रन्थं नस्तद्धिते सूत्र विषयकम्। अत्र
काशिकाकारः कथयति नकारान्तस्य भस्य टेर लोपः भवति तद्धिते प्रत्यये परतः। अर्थात यह एवं भूता प्रकृति वर्तते या च नकारान्ता वर्तते तस्य भसंज्ञकस्य प्रकृति विशेषस्य यह टी भागः तस्य लोपः भवति तद्धिते प्रत्यये परे। अत्र प्रयोगः वर्तते अग्निशर्मिः औडलोमिः। अत्र अग्निशर्मिः इति प्रयोगः अत्र वर्तते। अत्र औडलोमिः इति प्रयोगोऽपि वर्तते। अग्निशर्मन् इति शब्दः, कश्चन अग्निशर्मा इति नामधेयः जनः। एवं एव उडुलोमन शब्दः, अग्निशर्मन शब्दः, उडुलोमन शब्दः। अत्र बहुवादित्वात् तत्र इञ प्रत्ययः भवति। तेन अग्निशर्मन इ उडुलोमन इ इति जायते। इत्वात् आदिवृद्धिर्भवति। तैते श्वचामादेति सूत्रेण तेन आग्निशर्मन औडुलोमन इति रूपं जायते। अत्र तद्धित प्रत्ययः इ प्रत्ययः भवति। तस्मिन् परे अत्र टी भवति। आग्निशर्मन इत्यत्र अन इति, औडुलोमन इत्यत्रापि अन इति। तस्य अत्र अन इति भसंज्ञकस्य टी भागस्य लोपः नश्यति सूत्रेण कृते वर्णसम्मेलने स्वाधिकारे च कृते सति आग्निशर्मिः औडुलोमिः इति उदाहरणद्वयं सिद्ध्यति। बहुवादित्वात् इञ प्रत्ययः अत्र तत्रैव लिखितमस्ति। प्रश्नः भवति अत्र सूत्रे न इति पदं किमर्थं वर्तते? न काचन आवश्यकता वर्तते। तदा उच्यते न इति पदं नोच्यते चेत् तर्हि सात्वतः एतस्य सिद्धिः न स्यात्। सात्वत इति शब्दः सस्वति भवः शाश्वतः। अत्र अपि टेर लोपः स्यात्। तेन सात्वः इति रूपं स्यात्, न तु सात्वतः। तद्धित इति किम्? शर्मणा शर्मणे अत्र सुप्रत्ययः, ट प्रत्ययः ङे प्रत्ययः चेत् अत्र तद्धिते इति न कथितं स्यात्, प्रत्यये परे इति कथितं स्यात्। तर्हि अत्रापि टीलोपे कृते सति शर्मा शर्मे इति रूपं स्यात्, न तु शर्मणा शर्मणे इति। एतदर्थम् अत्र तद्धित इति कृतं वर्तते। अग्रे तावत् एकं वार्तिकम् अत्र उपन्यस्तं। नान्तस्य टीलोपे सब्रह्मचारी पीठसर्पि कलापि कुथिमि तैतिली जाजलि लांगलि शिलालि शिखंडी सूकर सद्म सुपर्वणाम उपसंख्यानम कर्तव्यम्। अर्थात एते प्रयोगाः सिद्ध्यन्ति नान्तस्य टीलोपे सति। अत्र ये इन्नन्ताः तेषाम् इणर्णपत्ति इति सूत्रेण प्रकृतिभावः प्राप्तः। ये तु अनन्ताः तेषाम् अन इति सूत्रेण प्रकृतिभावः प्राप्तः। तेन सब्रह्मचारिणः इमे इति विग्रहे अत्र यदा सब्रह्मचारिण शब्दात् अत्र सब्रह्मचारिणाम् इदम् अत्र विग्रहः स्यात्। सब्रह्मचारिणः इमे इति विग्रहे अत्र तस्येदपि सूत्रेण अणि प्रत्यये कृते सति अत्र टेः इन इति भागस्य लोपे सब आदि वृद्धौ च सत्याम् सा ब्रह्मचाराः इति रूपं निषेधते। एवमेव पीठसर्पिणः इमे पैठसर्पाः। अत्र पीठसर्पिण शब्दात् अत्र अणप्रत्ययः तस्येदपि सूत्रेण
कलापिना प्रोक्तम अधीयते कालापः तेन प्रोक्तया सूत्रेण अण् प्रत्ययः अत्र कलापिनी शब्दः तत्रापि टीलोपः भवति कुथुमिनः कौथुमाः कुथुमिनः इमे कौथुमाः अत्रापि अण् प्रत्ययः एवं तैतिल जाजलिनौ आचार्यो तत्कृतः ग्रन्थः उपचारा तैतिली जाजलि शब्दाभ्याम अभिधीयते तम ग्रंथम अधीयते तैतिला अर्थात तैतिलिन शब्द जाजलिन इति शब्द अत्र यद्यपि एतौ तैतिली जाजली एतौ आचार्यौ अथ च एतौ शब्दौ अपि आचार्य बोधकौ वर्तेते संज्ञात्वेन किंतु अत्र तैतिरीजाजरी शब्दाभ्याम लक्षणया अत्र तत्कृतः ग्रन्थः गृह्यते तर्हि तं ग्रन्थम् अधीयते ये ते तैतिलाः इति सूत्रेण एवं रूपेण अत्र तैतिल शब्दात् अण् प्रत्यय कृते सति टील तैतिलिन इति शब्दः वर्तते इन इत्यस्य लोपे सति तैतिलाः इति भवति एवं जाजलिना प्रोक्तम अधीयते इति जाजलाः अत्रापि इन भागस्य लोपे कृते जाजलाः भवति शैशिकेषु अर्थेषु वृद्धत्वात् अत्र छः प्राप्नोति शैशिकेषु अर्थेषु ये शैशिकाः अर्थाः कथिताः सन्ति तत्र वृद्धत्वात् अत्र छः प्राप्नोति वृद्धाच्छ इति सूत्रेण कुत्र एतेषु विषये किन्तु अत्र न भवति अनेन सूत्रेण अत्र अण् प्रत्ययः जायते एवं लाङ्गलाः शैशालाः शैलालाः क्षमतां शैलालाः अत्र लाङ्गलः अस्ति अस्य इति लाङ्गली एवमेव शिलाला अस्ति अस्य इति शैलाली तेन अत्र लाङ्गलिन शब्दात् शैशिलेन शब्दात् तत्रापि अण् प्रत्यय कृते सति लाङ्गलाः शैशिलाः एवं शिखण्डिन शब्दः अत्र शिखण्डिनः इमे शैखण्डाः अत्रापि अण् प्रत्ययः आदिवृद्धौ अत्रापि शिखण्डिन इत्यत्र इन इति घटकस्य टी भागस्य लोपः भवति अनेन सूकर सद्मनि इति शब्दः वर्तते न अन्नन्तः वर्तते अत्रापि अनभागस्य लोपः भवति अत्रापि इदं तस्येदपि सूत्रेण अण् प्रत्ययः सुकर सद्मनः इमे सौकर सद्माः एवं सुपर्वणः इमे सौपर्वाः सुपर्वण शब्दादपि न स्थितिः इति सूत्रेण टी लोपः भवति अण् प्रत्यय कृते सति एवं विचारः एतस्य वर्तते अग्रेपि अत्र विचारः अत्र अश्वनः विकार उपसंख्यानम् इति वार्तिकं वर्तते तेन अश्वनो विकारः आश्मः अत्रापि अण् प्रत्ययः तस्य विकारः इति सूत्रेण अथ च टी लोपः अनेन न स्थितिः सूत्रेण चर्मणः कोश उपसंख्यानम् चार्मः कोशः चर्मणो अन्यः अत्र चर्मन शब्दात् अत्र विकारः चार्मः कोशः शुनः संकोच उपसंख्यानम् शौवः संकोचः तो शुनः इदम् एवं क्षमताम् शुनः विकारः सौवः संकोचः शौवनः अन्यः अव्ययानां च सायं प्रातिपदिकाद्यर्थमुपसंख्यानम् अर्थात् सायं प्रतीका तत्र अव्ययानां सायं प्रातिकाद्यर्थम उपसंख्यानम् तो सायं प्रातिकाद्यर्थम उपसंख्यानम् इत्यस्य किं तात्पर्यम्
अर्थात सायं प्रातिकाः ये अर्थाः तेषाम् अर्थानाम् उपसंख्यानं कर्तव्यम्। तत्र के पुनः सायं प्रातिकादयः सन्ति तथा सायं प्रातिकादयः के वर्तन्ते तदा उच्यते येषाम् अव्ययानाम् अविहितः टिलोपः। येषाम् अव्ययानाम् टिलोपः न विहितः किंतु प्रयोगे दृश्यते ते सायं प्रातिक प्राकाराः शब्दाः अत्र ग्रहणीयाः। यथा सायं प्रातर्भवः सायं प्रातिकः पुनर्पुनर्भवः पौनः पुनिकः एवं बहिर्भवाः बाह्याः कुतः कुताः जाताः कौतुस्कुतः। अत्र कालाट्ठ इति सूत्रेण ठञ् प्रत्ययः विहितः वर्तते। एवमेव उच्यते अत्र टिट्टुलौ तु नेष्येते अनयोः प्रत्यययोः ग्रहणम् अत्र न भवति। तेन आरातीयः शाश्वतिकः शाश्वतः अत्र आरातीयः अत्र छ प्रत्ययः शाश्वतिकः इत्यत्र शाश्वत शब्दात् अत्र ठक् प्रत्ययः शाश्वतः इत्यत्र अण् प्रत्ययः एतेषु परेषु अत्रापि टिलोपः न भवति इत्येवम् अत्र प्रतिपादितं वर्तते। अधुना तावत् भाष्यग्रन्थं पश्यामः। भाष्यकारः किं वदति अत्र। भाष्यकारस्य तथैव एतद्वार्तिकं यस्य व्याख्यानम् अधुनैव काशिकाग्रन्थे अस्माभिः कृतं तद्वार्तिकं भवति नान्तस्य टिलोपे सब्रह्मचारी पीठसर्पि कलापि कुथुमि तैतिरि जाजलि लांगलि शिलालि शिखंडि सूकर सद् सुपर्वणाम उपसंख्यानम्। अर्थात एतेषां समेषां नकारान्तस्य टिलोपे सब्रह्मचारिन् पीठसर्पिन् कलापिन् कुथुमिन् तैतलिन् जाजलिन् लांगलिन् शिलालिन् शिखंडिन् सूकर सद्मन् सुपर्वन् इत्येतेषाम् अत्र उपसंख्यानं कर्तव्यम्। अर्थात् एतेषामपि टेर्लोपः भवति। अत्र सब्रह्मचारिणः इमे सा ब्रह्मचारी यथा पूर्वमुक्तम् आसीत् तस्येदमत्र अण् प्रत्ययः। एवं पीठसर्पिणः इमे पैठसर्पाः एवं कलापिनः इमे कालापाः कुथुमिनः इमे कौथुमाः तैतिलिनः इमे तैतिलाः जाजलिनः इमे जाजलाः लांगलिनः इमे लांगलाः शिलालिनः इमे शैलालाः शिखंडिनः इमे शैखंडाः सूकर सद्मनः इमे सौकर सद्मः सुपर्वणः इमे सौपर्वा सर्वत्र अत्र तस्येदं सूत्रेण अण् प्रत्ययः अनेन च तत्र टेर्लोपः भवति। अत्र अपरमपि कथनं वर्तते। अत्र उच्यते अत्र भिन्नः भिन्नः प्रत्ययः भिन्नेन भिन्नेन सूत्रेण अपि भवति इति वक्तुं शक्यते। सब्रह्मचारिणः इमे तस्येदिति अण् प्रत्ययः पीठेन सर्पति इति पीठ सर्पी अत्रापि तस्येदिति सूत्रेण अण् प्रत्ययः कलापिनः प्रोक्तमिति कालापाः अत्र कपालिनो अण् इति सूत्रेण अण् प्रत्ययः। एवं ततो अध्येत्री वेदित्रोरणः इति प्रोक्ता लुक् भवति तथैवपि भवति। अथ च अत्र एवमेव कलापिनः प्रोक्तम् अधीते कापिलाः कालापाः कुथुमिनः प्रोक्तम् अधीते कौथुमाः तैतिलिनः प्रोक्तम् अधीते तैतिलाः जाजलिनः प्रोक्तम् अधीते जाजलाः लांगलिनः इति विषये कुथुमिनः प्रोक्तम् अतः कुथुमिनः प्रोक्तम् अधीयते तेन प्रोक्तम् सूत्रेण अण् प्रत्ययः। एवं सूकर सद्मनः इमे सौकर सद्माः
सुपर्वणः में सौपर्वात्रात् तस्येति सूत्रे अण् प्रत्ययः। अग्रे तावत् चर्मणः कोश उपसंख्यानं कर्तव्यम् इत्यपि वार्तिकः। चार्मः चर्मणः विकारः कोशः इति चर्मणः कोशः चार्मः इति भवति। अस्य विचारः अत्र पूर्वं जातः। अश्वनो विकारः उपसंख्यानम् अश्वनो विकारः आश्म अत्रापि टी लोपे सति इत्थं भवति। शूनः संकोचे शौचः संकोचः शूनः अयं शौवः अत्र श्वन शब्दस्य अनिति अंशस्य न टेः लोपः भवति तेन अत्र शु इति जायते तत्र श्वव इति भवति श्व इति अत्र ऐच् कृते सति शौवः भवति शौवः संकोचः। अव्ययानां सायं प्रातिकाद्यर्थम् इति वार्तिकम्। अव्ययानां च सायं प्रातिकाद्यर्थम् उपसंख्यानं कर्तव्यम्। सायं प्रातिकाद्यर्थ अव्ययानामपि टेर् लोपस्य उपसंख्यानं करणीयम् इति तात्पर्यं वर्तते। किं प्रयोजनं? सायं प्रतीकाद्यर्थम्। सायं प्रातः भवः सायं प्रतीकः पुनः पुनः भवः पौनः पौनिकः। सायं प्रातः शब्दात् द्वन्द्वात् कालात् ठञ् इति सूत्रेण अत्र ठञ् प्रत्ययः। एवं यथा कथञ्चित् काल शब्दादपि ठन् प्रत्ययः भवति इति तात्पर्यं वर्तते। पौनः पौनिकः इत्यत्रापि तथैव कालात् ठञ् इति सूत्रेण ठञ् प्रत्ययः। शाश्वतिके प्रतिषेधो वक्तव्यः अर्थात् शाश्वतिक विषये अत्र प्रतिषेधः करणीयः। उच्यते न वक्तव्यः कथं? निपातनात् एव एतस्य सिद्धिर्भवितुम् अर्हति। प्रश्नः भवति कथं निपातनं भवान् कर्तुं शक्नोति? उच्यते येषां च विरोधः शाश्वतिकः इति अयं प्रयोगः तत्र वर्तते सूत्रे। तेन अत्र शाश्वतिकः इत्यत्र टेर् लोपः न भवति इति वक्तुं शक्यते। एवं तर्हि शाश्वते प्रतिषेधो वक्तव्यः। अतः शाश्वते प्रतिषेधः करणीयः तेन शाश्वतं भवति। अत्र टेर् लोपो न भवति इत्यर्थः। इत्थम् एतस्यापि सूत्रस्य व्याख्यानं सम्पन्नम्। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।